नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तुते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तुते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तुते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तुते। आद्यन्तरहिते देवी आदिशक्ति महेश्वरी योगज्ञे योगसम्भूते महालक्ष्मी नमोऽस्तुते। स्थूल सूक्ष्म महारौद्रे महाशक्ति महोदरे सर्वपापहरे देवी महालक्ष्मी नमोऽस्तुते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातः महालक्ष्मी नमोऽस्तुते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्सिते जगन्मातः महालक्ष्मी नमोऽस्तुते। महालक्ष्म्यष्टकम् स्तोत्रम् यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यम् प्राप्नोति सर्वदा। एककाले पठेन्नित्यम् महापापविनाशनम् द्विकालम् यः पठेन्नित्यम् धनधान्यसमन्वितः त्रिकालम् यः पठेन्नित्यम् महाशत्रुविनाशनम् महालक्ष्मी भवेन्नित्यम् प्रसन्ना वरदा शुभा। इति श्रीमहालक्ष्मी अष्टकम् सम्पूर्णम्।